श्रीगुरुभ्यो नमः। हरिः ओम्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विषये भवरूपिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। वागर्ताविकसंवृत्तौ वागर्थप्रतिपत्तये जगदस्मितरौ वन्दे पार्वती परमेश्वरौ। चित्रं वडदरो मूले वृद्धा शिष्या गुरुर्युवा। गुरुस्तु मौनं व्याख्यानं शिष्यास्तच्छिन्न संशयः। 6151 6151 34ஆம் பஞ்சாதி. இன்னைக்கு அறப்பஞ்சாதியாக சொல்கிறோம். ஓம் தேவா வை தேவயஜனமத்யவசாய திசோ ந பிராஜானந்தே ஏன்யோன்யமுபாதாவந்த்வயா பிரஜானாமத்வயேதி தேதித்யாகம் சமத்ரியந்தத்வயா பிரஜானாமேதி சாப்ரவீத். देवा वै देवयजनमध्यवसाय दिशो न प्राजानन्ते येनोऽन्यमुपादावन्त्वया प्रजानामत्वयेति समर्प्रियन्ततया प्रजानामीति सादरीत्. देवा वै देवयजनमध्यवसाय दिशो न प्राजानन्ते येनोऽन्यमुपादावन्त्वया प्रजानामत्वयेति समर्पयन्तत्वया प्रजानामीति साब्रवीत्. वरं वृणै मत्प्रायणा एव वो यज्ञामदुदयना असन्निधि तस्मादादित्यः प्रायणीयो यज्ञानामादित्य उदयनीयः पञ्चदेवता यजति पञ्चदिशो दिशां प्रज्ञात्यै. अथो पञ्चाक्षरा पङ्क्तिः पाङ्क्तो यज्ञो यज्ञमेवावरुन्धे पथ्यागस्वस्तिमयजन् प्राचीमेव तया दिशं प्राजानन्नग्निना दक्षिणा सोमेन प्रतीचीगं सवित्रोदीचीमदित्योर्ध्वाम्. पथ्यागस्वस्तिं यजति प्राचीमेव तया दिशं प्रजानाति पथ्यागस्वस्तिभिष्ट्वाग्निशोमौ यजति चक्षुषी वा एते यज्ञस्य यदग्निशोमौ ताभ्यामेवानुपश्यति. स्वस्ति विश्वानि शोमौ यजति
अग्ने सोमाविष्ट्वा सवितारं यजति सवितृप्रसूत एवानुपश्यति सवितारमिष्ट्वादितिं यजतीयं वा अदितिरस्यामेव प्रतिष्ठायानुपश्यत्यदितिमिष्ट्वा मारुतिमृचमन्वाह मरुतो वै अग्निशोमा विश्वा सवितारं यजति सवितृप्रसूत एवानुपश्यति सवितारमिष्ट्वादितिं यजतीयं वा अदितिरस्यामेव प्रतिष्ठायानुपश्यत्यदितिमिष्ट्वा मारुतिमृचमन्वाह मरुतो वै अग्निशोमा विश्वा सवितारं यजति सवितृप्रसूत एवानुपश्यति सवितारमिष्ट्वादितिं यजतीयं वा अदितिरस्यामेव प्रतिष्ठायानुपश्यत्यदितिमिष्ट्वा मारुतिमृचमन्वाह मरुतो वै देवानां विशो देवविषं खलु वै कल्पमानं मनुष्यविषमनुकल्पते यन्मारुतिमृचमन्वाह विषां क्लृप्त्यै ब्रह्मवादिनो वदन्ति प्रयाजवदननुयाजं प्रायणीयं कार्यमनुयाजवत् देवानां विशो देवविषं खलु वै कल्पमानं मनुष्यविषमनुकल्पते यन्मारुतिमृचमन्वाह विषां क्लृप्त्यै ब्रह्मवादिनो वदन्ति प्रयाजवदननुयाजं प्रायणीयं कार्यमनुयाजवत् देवानां विशो देवविषं खलु वै कल्पमानं मनुष्यविषमनुकल्पते यन्मारुतिमृचमन्वाह विषां क्लृप्त्यै ब्रह्मवादिनो वदन्ति प्रयाजवदननुयाजं प्रायणीयं कार्यमनुयाजवत् अप्रयाजमुदयनीयमिति मे वै प्रयाजा अमी अनुयाजा सैव सा यज्ञस्य सन्ततिस्तत्तथा न कार्यमात्मा वै प्रयाजाः प्रजानुयाजा यत्प्रयाजानन्तर्यादात्मानम् अप्रयाजमुदयनीयमिति मे वै प्रयाजा अमी अनुयाजा सैव सा यज्ञस्य सन्ततिस्तत्तथा न कार्यमात्मा वै प्रयाजा प्रजानुयाजा यत्प्रयाजानन्तर्यादात्मानम् अप्रयाजमुदयनीयमिति मे वै प्रयाजा अमी अनुयाजा सैव सा यज्ञस्य सन्ततिस्तत्तथा न कार्यमात्मा वै प्रयाजा प्रजानुयाजा यत्प्रयाजानन्तर्यादात्मानम् अन्तर्याद्यदनुयाजानन्तर्यात् प्रजामन्तर्याद्यतः खलु वै यज्ञस्य विततस्य न क्रियते तदनु यज्ञः परा भवति यज्ञं परा भवन्तं यजमानो नो अन्तर्याद्यदनुयाजानन्तर्यात् प्रजामन्तर्याद्यतः खलु वै यज्ञस्य विततस्य न क्रियते तदनु यज्ञः परा भवति यज्ञं परा भवन्तं यजमानो नो अन्तर्याद्यदनुयाजानन्तर्यात् प्रजामन्तर्याद्यतः खलु वै यज्ञस्य विततस्य न क्रियते तदनु यज्ञः परा भवति यज्ञं परा भवन्तं यजमानो नो परा भवति प्रयाजवदेवानुयाजवत्प्रायणीयं कार्यं प्रयाजवदनुयाजवदुदयनीयन्नात्मानमन्तरेति
न प्रजान्न यज्ञः परा भवति न यजमानः प्रायणीयस्य निष्कास उदयनीयमभिनिर्भवति सैव सा यज्ञस्य प्रायणीयस्य याज्यायत्ता उदयनीयस्य याज्याः कुर्यात् पराङ्गमुल्लोकमारोहेत् प्रमायुकस्याद्या प्रायणीयस्य पुरोनुवाक्या आस्ता उदयनीयस्य याज्याः करोत्यस्मिन्नेव लोके प्रतिष्ठति सन्दर्या प्रायणीयस्य याज्यायत्ता उदयनीयस्य याज्याः कुर्यात् पराङ्गमुल्लोकमारोहे प्रमायुकस्याद्या प्रायणीयस्य पुरोनुवाक्या आस्ता उदयनीयस्य याज्याः करोत्यस्मिन्नेव लोके प्रतिष्ठति सन्दर्या प्रायणीयस्य याज्यायत्ता उदयनीयस्य याज्याः कुर्यात् पराङ्गमुल्लोकमारोहे प्रमायुकस्याद्या प्रायणीयस्य पुरोनुवाक्या आस्ता उदयनीयस्य याज्याः करोत्यस्मिन्नेव लोके प्रतिष्ठति प्रज्ञात्यै पश्यत्यनुयाजवद्यजमानोऽनुपुरोऽनुवाक्या आस्ता अष्टौ च प्रज्ञात्यै पश्यत्यनुयाजवद्यजमानोऽनुपुरोऽनुवाक्या आस्ता अष्टौ च प्रज्ञात्यै पश्यत्यनुयाजवद्यजमानोऽनुपुरोऽनुवाक्या आस्ता अष्टौ च कद्रोश्च वै सुपर्णी च आत्मरूपयोरस्पर्धेतागं सा कद्रोः सुपर्णीमजयत्सा ब्रवीत् तृतीयस्यामितो दिवि सोमस्तमाहरतेनात्मानं निष्क्रीणीष्वेतीयं वै कद्रोश्च वै सुपर्णी च आत्मरूपयोरस्पर्धेतागं सा कद्रोः सुपर्णीमजयत्सा ब्रवीत् तृतीयस्यामितो दिवि सोमस्तमाहरतेनात्मानं निष्क्रीणीष्वेतीयं वै कद्रोश्च वै सुपर्णी च आत्मरूपयोरस्पर्धेतागं सा कद्रोः सुपर्णीमजयत्सा ब्रवीत् तृतीयस्यामितो दिवि सोमस्तमाहरतेनात्मानं निष्क्रीणीष्वेतीयं वै कद्रोरसौ सुपर्णी छन्दागंसि सौपर्णेयाः सा ब्रवीदस्मै वै पितरौ पुत्रान् बिभृतस्तृतीयस्यामितो दिवि सोमस्तमाहरतेनात्मानं निष्क्रीणीष्व कद्रोरसौ सुपर्णी छन्दागंसि सौपर्णेयाः सा ब्रवीदस्मै वै पितरौ पुत्रान् बिभृतस्तृतीयस्यामितो दिवि सोमस्तमाहरतेनात्मानं निष्क्रीणीष्व कद्रोरसौ सुपर्णी छन्दागंसि सौपर्णेयाः सा ब्रवीदस्मै वै पितरौ पुत्रान् बिभृतस्तृतीयस्यामितो दिवि
इति मा कद्रोरवोचदिति जगत्युदपतच्चतुर्दशाक्षरा सती सा प्राप्यन्यवर्तत तस्यै द्वे अक्षरे अमीयेतागं सा पशुभिश्च दीक्षया जागच्छत् तस्माज्जगति छन्दसाम् इति मा कद्रोरवोचदिति जगत्युदपतच्चतुर्दशाक्षरा सती सा प्राप्यन्यवर्तत तस्यै द्वे अक्षरे अमीयेतागं सा पशुभिश्च दीक्षया जागच्छत् तस्माज्जगति छन्दसाम् इति मा कद्रोरवोचदिति जगत्युदपतच्चतुर्दशाक्षरा सती सा प्राप्यन्यवर्तत तस्यै द्वे अक्षरे अमीयेतागं सा पशुभिश्च दीक्षया जागच्छत् तस्माज्जगति छन्दसाम् अशव्यतमा तस्मात् पशुमन्तं दीक्षोपनमति दृष्टुगुदपतत्रयोदशाक्षरा सती सा प्राप्यन्यवर्तत तस्यै द्वे अक्षरे अमीयेतागं सा दक्षिणाभिश्च अशव्यतमा तस्मात् पशुमन्तं दीक्षोपनमति दृष्टुगुदपतत्रयोदशाक्षरा सती सा प्राप्यन्यवर्तत तस्यै द्वे अक्षरे अमीयेतागं सा दक्षिणाभिश्च अशव्यतमा तस्मात् पशुमन्तं दीक्षोपनमति दृष्टुगुदपतत्रयोदशाक्षरा सती सा प्राप्यन्यवर्तत तस्यै द्वे अक्षरे अमीयेतागं सा दक्षिणाभिश्च तपसा चागच्छत् तस्मात् दृष्टुभो लोके माध्यन्दिने सवने दक्षिणानीयन्त एतत् खलु पावतप इत्याहुर्यस्वन्ददातीति गायत्र्युदपतच्चतुरक्षरा सत्यजया तपसा चागच्छत् तस्मात् दृष्टुभो लोके माध्यन्दिने सवने दक्षिणानीयन्त एतत् खलु पावतप इत्याहुर्यस्वन्ददातीति गायत्र्युदपतच्चतुरक्षरा सत्यजया तपसा चागच्छत् तस्मात् दृष्टुभो लोके माध्यन्दिने सवने दक्षिणानीयन्त एतत् खलु पावतप इत्याहुर्यस्वन्ददातीति गायत्र्युदपतच्चतुरक्षरा सत्यजया ज्योतिषा तमस्या अजाभ्यरुन्धतदजाया अजत्वगं सा सोमञ्चाहरच्चत्वारि चाक्षराणि साष्टाक्षरा समपद्यत ब्रह्मवादिनो वदन्ति ज्योतिषा तमस्या अजाभ्यरुन्धतदजाया अजत्वगं सा सोमञ्चाहरच्चत्वारि चाक्षराणि साष्टाक्षरा समपद्यत ब्रह्मवादिनो वदन्ति ज्योतिषा तमस्या अजाभ्यरुन्धतदजाया अजत्वगं सा सोमञ्चाहरच्चत्वारि चाक्षराणि साष्टाक्षरा समपद्यत ब्रह्मवादिनो वदन्ति कस्मात् सत्याद् गायत्री कनिष्ठा छन्दसागं सती यज्ञमुखं परीयायेति यदेवादः सोममाहरत् तस्माद्यज्ञमुखं पर्यैतस्मात् तेजस्विनी तमापद्भ्यां द्वे सवने समगृह्णान्मुखेनैकम् अस्मात् सत्याद् गायत्री कनिष्ठा छन्दसागं सती यज्ञमुखं परीयायेति यदेवादः
यन्मुखेन समगृह्णात् तदधयत्तस्माद्वे सवने शुक्रवती प्रातः सवनं च माद्यन्दिनं च तस्मात् तृतीयसवनऋजीषमभिषृण्वन्ति धीतमिव हि मन्यन्ते यन्मुखेन समगृह्णात् तदधयत्तस्माद्वे सवने शुक्रवती प्रातः सवनं च माद्यन्दिनं च तस्मात् तृतीयसवनऋजीषमभिषृण्वन्ति धीतमिव हि मन्यन्ते यन्मुखेन समगृह्णात् तदधयत्तस्माद्वे सवने शुक्रवती प्रातः सवनं च माद्यन्दिनं च तस्मात् तृतीयसवनऋजीषमभिषृण्वन्ति धीतमिव हि मन्यन्ते आशिरमवनयति स शुक्रत्वा याथो संभरत्येवैनत्तगं सोममाह्रियमाणं गन्धर्वो विश्वावसुः पर्यमुष्णात् स तिस्रो रात्रिः परिमुषितो वसत् तस्मात् तिस्रो रात्रिः क्रीतः सोमो वसति आशिरमवनयति स शुक्रत्वा याथो संभरत्येवैनत्तगं सोममाह्रियमाणं गन्धर्वो विश्वावसुः पर्यमुष्णात् स तिस्रो रात्रिः परिमुषितो वसत् तस्मात् तिस्रो रात्रिः क्रीतः सोमो वसति आशिरमवनयति स शुक्रत्वा याथो संभरत्येवैनत्तगं सोममाह्रियमाणं गन्धर्वो विश्वावसुः पर्यमुष्णात् स तिस्रो रात्रिः परिमुषितो वसत् तस्मात् तिस्रो रात्रिः क्रीतः सोमो वसति ते देवा अब्रुवन् स्त्रीकामा वै गन्धर्वा स्त्रिया निष्क्रीणामेति ते वाचज्ञस्त्रियमेकहायनीं कृत्वा तया निरक्रीणन् सारोहिद्रूपं कृत्वा गन्धर्वेभ्यः ते देवा अब्रुवन् स्त्रीकामा वै गन्धर्वा स्त्रिया निष्क्रीणामेति ते वाचज्ञस्त्रियमेकहायनीं कृत्वा तया निरक्रीणन् सारोहिद्रूपं कृत्वा गन्धर्वेभ्यः ते देवा अब्रुवन् स्त्रीकामा वै गन्धर्वा स्त्रिया निष्क्रीणामेति ते वाचज्ञस्त्रियमेकहायनीं कृत्वा तया निरक्रीणन् सारोहिद्रूपं कृत्वा गन्धर्वेभ्यः अपक्रम्यातिष्ठत्तद्रोहितो जन्म ते देवा अब्रुवन्नपयुष्मदक्रमेन्नास्मानुपावर्तते विह्वयामः इति ब्रह्मगन्धर्वा अवदन्न गायन् देवाः सा देवान् गायत उपावर्तत अपक्रम्यातिष्ठत्तद्रोहितो जन्म ते देवा अब्रुवन्नपयुष्मदक्रमेन्नास्मानुपावर्तते विह्वयामः इति ब्रह्मगन्धर्वो अवदन्न गायन् देवाः सा देवान् गायत उपावर्तते अपक्रम्यातिष्ठत्तद्रोहितो जन्म ते देवा अब्रुवन्नपयुष्मदक्रमेन्नास्मानुपावर्तते विह्वयामः इति ब्रह्मगन्धर्वा अवदन्न गायन् देवाः सा देवान् गायत उपावर्तत अपक्रम्यातिष्ठत्तद्रोहितो जन्म ते देवा अब्रुवन्नपयुष्मदक्रमेन्नास्मानुपावर्तते विह्वयामः
इति ब्रह्मगन्धर्वा अवदन्न गायन् देवाः सा देवान् गायत उपावर्तत अपक्रम्यादिष्टद्रोहितो जन्मदे देवा अब्रुवन्नपयुष्मदक्रमीन्नास्मानुपावर्तते विह्वयामः इति ब्रह्मगन्धर्वा वदन्न गायन् देवाः सा देवान् गायत उपावर्तत अक्रम्यादिष्टद्रोहितो जन्मदे देवा अब्रुवन्नपयुष्मदक्रमीन्नास्मानुपावर्तते विह्वयामः इति ब्रह्मगन्धर्वा अवदन्न गायन् देवाः सा देवान् गायत उपावर्तत तस्मात् गायन्तः स्त्रियः कामयन्ते कामुका एनः स्त्रियो भवन्ति य एवं वेदाथो य एवं विद्वानपि जन्येषु भवति तेभ्य एव तदत्युत यद्बहुतयाः तस्मात् गायन्तः स्त्रियः कामयन्ते कामुका एनः स्त्रियो भवन्ति य एवं वेदाथो य एवं विद्वानपि जन्येषु भवति तेभ्य एव तदत्युत यद्बहुतयाः तस्मात् गायन्तः स्त्रियः कामयन्ते कामुका एनः स्त्रियो भवन्ति य एवं वेदाथो य एवं विद्वानपि जन्येषु भवति तेभ्य एव तदत्युत यद्बहुतयाः भवन्त्येकः यन्या क्रीणाति वाचैवैनगं सर्वया क्रीणाति तस्मादेकः यना मनुष्या वाचं वदन्त्यकूटया कर्णया काणया श्लोणया सप्तशपया क्रीणाति सर्वयैवैनं क्रीणाति यच्छ्वेतया आक्रीणीयात् दुश्चर्मा यजमानः स्यात् अवन्त्येकः यन्या क्रीणाति वाचैवैनं सर्वया क्रीणाति तस्मादेकः यना मनुष्या वाचं वदन्त्यकूटया कर्णया काणया श्रोणया सप्तशपया क्रीणाति सर्वयैवैनं क्रीणाति यच्छ्वेतया क्रीणीयात् दुश्चर्मा यजमानः स्यात् अवन्त्येकः यन्या क्रीणाति वाचैवैनं सर्वया क्रीणाति तस्मादेकः यना मनुष्या वाचं वदन्त्यकूटया कर्णया काणया श्रोणया सप्तशपया क्रीणाति सर्वयैवैनं क्रीणाति यच्छ्वेतया क्रीणीयात् दुश्चर्मा यजमानः स्यात् यत्कृष्णयानुस्तरणी स्यात् प्रमायुको यजमानः स्यात् यद्विरूपया वार्त्रघ्नी स्यात् स वान्यञ्जिनीयात् तं वान्योजिनीयादरुणया पिङ्गाक्ष्या क्रीणात्येतद्वै सोमस्य रूपगस्वयैवैनं देवतया क्रीणाति यत्कृष्णयानुस्तरणी स्यात् प्रमायुको यजमानः स्यात् यद्विरूपया वार्त्रघ्नी स्यात् स वान्यञ्जिनीयात् तं वान्योजिनीयादरुणया पिङ्गाक्ष्या क्रीणात्येतद्वै सोमस्य रूपगस्वयैवैनं देवतया क्रीणाति यत्कृष्णयानुस्तरणी स्यात् प्रमायुको यजमानः स्यात् यद्विरूपया वार्त्रघ्नी स्यात् स वान्यञ्जिनीयात् तं वान्योजिनीयादरुणया पिङ्गाक्ष्या क्रीणात्येतद्वै सोमस्य रूपगस्वयैवैनं देवतया क्रीणाति निष्क्रीणीष्व
प्रदक्षिणाभिश्च वदन्ति मन्यन्ते गन्धर्वेभ्यो बहुतयाः पिङ्गाक्ष्या दश च प्रदक्षिणाभिश्च वदन्ति मन्यन्ते गन्धर्वेभ्यो बहुतया पिङ्गाक्ष्या दश च प्रदक्षिणाभिश्च वदन्ति मन्यन्ते गन्धर्वेभ्यो बहुतया पिङ्गाक्ष्या दश च तद्हिरण्यमभवत्तस्मादद्भ्यो हिरण्यं पुनन्ति ब्रह्मवादिनो वदन्ति कस्मात् सत्यादनस्थिकेन प्रजाः प्रवीयन्ते स्तन्वतीर्जायन्त इति यद्धिरण्यं घृते वधाय जुहोति तस्मादद्भ्यो हिरण्यं पुनन्ति ब्रह्मवादिनो वदन्ति कस्मात् सत्यादनस्थिकेन प्रजाः प्रवीयन्ते स्तन्वतीर्जायन्त इति यद्धिरण्यं घृते वधाय जुहोति तद्धिरण्यमभवत्तस्मादद्भ्यो हिरण्यं पुनन्ति ब्रह्मवादिनो वदन्ति कस्मात् सत्यादनस्थिकेन प्रजाः प्रवीयन्ते स्तन्वतीर्जायन्त इति यद्धिरण्यं घृते वधाय जुहोति तस्मादनस्थिकेन प्रजाः प्रवीयन्ते स्तन्वतीर्जायन्त एतद्वा अग्नेः प्रियं धाम यद्घृतं तेजो हिरण्यमियन्ते शुक्रतनोरिदं वर्च इत्याह स तेजसमेवैनगुं सतनुम् तस्मादनस्थिकेन प्रजाः प्रवीयन्ते स्तन्वतीर्जायन्त एतद्वा अग्नेः प्रियं धाम यद्घृतं तेजो हिरण्यमियन्ते शुक्रतनोरिदं वर्च इत्याह स तेजसमेवैनगुं सतनुम् तस्मादनस्थिकेन प्रजाः प्रवीयन्ते स्तन्वतीर्जायन्त एतद्वा अग्नेः प्रियं धाम यद्घृतं तेजो हिरण्यमियन्ते शुक्रतनोरिदं वर्च इत्याह स तेजसमेवैनगुं सतनुम् करोत्यथो संभरत्येवैनं यदबद्धमवदध्याद्गर्भाः प्रजानां परापातुकास्योर्बद्धमवदधाति गर्भाणां धृत्यैनिष्टक्यं बध्नाति प्रजानां प्रजननाय करोत्यथो संभरत्येवैनं यदबद्धमवदध्याद्गर्भाः प्रजानां परापातुकास्योर्बद्धमवदधाति गर्भाणां धृत्यैनिष्टक्यं बध्नाति प्रजानां प्रजननाय करोत्यथो संभरत्येवैनं यदबद्धमवदध्याद्गर्भाः प्रजानां परापातुकास्योर्बद्धमवदधाति गर्भाणां धृत्यैनिष्टक्यं बध्नाति प्रजानां प्रजननाय वाग्वा एषा यत्सोमक्रयणीजोरसीत्याह यद्धि मनसा जपते तद्वाचा वदति धृता मनसेत्याह मनसा हि वाग्धृता जुष्टा विष्णव इत्याह वाग्वा एषा यत्सोमक्रयणीजोरसीत्याह यद्धि मनसा जपते तद्वाचा वदति धृता मनसेत्याह मनसा हि वाग्धृता जुष्टा विष्णव इत्याह वाग्वा एषा यत्सोमक्रयणीजोरसीत्याह यद्धि मनसा जपते तद्वाचा वदति धृता मनसेत्याह मनसा हि वाग्धृता जुष्टा विष्णव इत्याह यज्ञो वै विष्णुर्यज्ञायैवैनाञ्जुष्टां करोति तस्यास्ते सत्यसवसः प्रसव इत्याह स
सवितृप्रसूतामेव वाचमवरुन्धे काण्डे काण्डे वै क्रियमाणे यज्ञगं रक्षागुंसि यज्ञो वै विष्णुर्यज्ञायैवैनादृष्टाः करोति तस्यास्ते सत्यसवसप्रसवैत्याः सवितृप्रसूतामेव वाचमवरुन्धे काण्डे काण्डे वै क्रियमाणे यज्ञगं रक्षागुंसि यज्ञो वै विष्णुर्यज्ञायैवैनादृष्टाः करोति तस्यास्ते सत्यसवसप्रसवैत्याः सवितृप्रसूतामेव वाचमवरुन्धे काण्डे काण्डे वै क्रियमाणे यज्ञगं रक्षागुंसि जिघागं सन्त्येष खलु वा अरक्षो हतः पन्थायोऽग्नेश्च सूर्यस्य चक्षुरारुहमग्ने रक्ष्मः कनीनिकामित्याह य एवारक्षो हतः पन्थास्तगं समारोहति यस्य चक्षुरारुहमग्ने रक्षः कनीनिकामित्याह य एवारक्षो हतः पन्थास्तगं समारोहति निरापुंसन्त्येष खलु वा अरक्षो हतः पन्थायोऽग्नेस्य सूर्यस्य चक्षुरारुहमग्ने रक्षः कनीनिकामित्याह य एवारक्षो हतः पन्थास्तगं समारोहति वाग्वा एषा यत्सोमक्रयणीचिदसि मनासीत्याह शास्त्येवैनामेतत्तस्माच्छिष्टाः प्रजा जायन्ते चिदसीत्याह यद्धि मनसा चेतयते वाग्वा एषा यत्सोमक्रयणीचिदसि मनासीत्याह शास्त्येवैनामेतत्तस्माच्छिष्टाः प्रजा जायन्ते चिदसीत्याह यद्धि मनसा चेतयते वाग्वा एषा यत्सोमक्रयणीचिदसि मनासीत्याह शास्त्येवैनामेतत्तस्माच्छिष्टाः प्रजा जायन्ते चिदसीत्याह यद्धि मनसा चेतयते तद्वाचा वदति मनासीत्याह यद्धि मनसाभिगच्छति तत्करोति धीरसीत्याह यद्धि मनसा ध्यायति तद्वाचा तद्वाचा वदति मनासीत्याह यद्धि मनसा विगच्छति तत्करोति धीरसीत्याह यद्धि मनसा ध्यायति तद्वाचा तद्वाचा वदति मनासीत्याह यद्धि मनसा विगच्छति तत्करोति धीरसीत्याह यद्धि मनसा ध्यायति तद्वाचा वदति दक्षिणासीत्याह वदति